अथ समाधिपादः अथ समाधिपादः अथ योगानुशासनम् अथ योगानुशासनम् योगः चित्तवृत्तिनिरोधः योगः चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानम् तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारोप्यम् इतरत्र वृत्तिसारोप्यम् इतरत्र वृत्तयः पञ्चतयः क्लिष्टाः वृत्तयः पञ्चतयः क्लिष्टाः प्रमाण विपर्यय विकल्पा निद्रा स्मृतयः प्रमाण विपर्यय विकल्पा निद्रा स्मृतयः प्रत्यक्ष अनुमान आगमाः प्रमाणानि प्रत्यक्ष अनुमान आगमाः प्रमाणानि विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रत्यक्षम् विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रत्यक्षम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना तमोवृत्तिर्निद्रा अभावप्रत्ययालम्बना तमोवृत्तिर्निद्रा अनुभूतविषय असम्प्रमोषः स्मृतिः अनुभूतविषय असम्प्रमोषः स्मृतिः अभ्यासवैराग्याभ्याम् तन्निरोधः अभ्यासवैराग्याभ्याम् तन्निरोधः